ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ರುದ್ರದೇವರು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹದೇವರ ದರ್ಶನವನ್ನು ಪಡೆದುಕೊಂಡಾಗ ಒಂದು ಸ್ತೋತ್ರವನ್ನು ಹೇಳಿದರು. ಆ ಸ್ತೋತ್ರದಿಂದ ಎರಡು ಸಾಲನ್ನು ಇಂದು ನಾವು ಪಾರಾಯಣ ಮಾಡುತ್ತಿದ್ದೇವೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹ ದರ್ಶನ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅಪಾರ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಈ ಜನ್ಮದಲ್ಲಿ ಮಾಡಿದ ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ. ಸಕಲ ಕಷ್ಟ ಮತ್ತು ಸಂಕಟಗಳಿಂದ ತುಂಬ ಬೇಗ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಹಾಗೂ ಶತ್ರುನಾಶವಾಗುತ್ತದೆ. ಈ ಮಂತ್ರದಲ್ಲಿ ರುದ್ರದೇವರು ನರಸಿಂಹದೇವರಿಗೆ ನಾಲ್ಕು ಕೈಗಳಿವೆ, ದೊಡ್ಡ ಕಣ್ಣುಗಳಿವೆ ಎಂದು ಹೇಳುತ್ತಿದ್ದಾರೆ. ನರಸಿಂಹದೇವರು ಸರ್ವ ಆಭರಣಗಳನ್ನು ಧರಿಸಿದ್ದಾರೆ, ದಿವ್ಯ ವಸ್ತ್ರವನ್ನು ಧರಿಸಿದ್ದಾರೆ ಹಾಗೂ ದಿವ್ಯ ಮಾಲೆಯನ್ನು ಧರಿಸಿದ್ದಾರೆ ಎಂದು ಕೂಡ ಈ ಮಂತ್ರದಲ್ಲಿ ಹೇಳಲಾಗಿದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕೆಲವರಿಗೆ ಸೂರ್ಯೋದಯದ ಸಮಯದಲ್ಲಿ ತಲೆನೋವು ಬರುತ್ತದೆ. ನಿಮಗೂ ಇಂತಹ ಸಮಸ್ಯೆ ಇದ್ದರೆ ಒಂದು ಚಮಚ ಬೆಲ್ಲದ ಪುಡಿಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದಕ್ಕೆ ಅರ್ಧ ಚಮಚ ಕರಿಎಳ್ಳನ್ನು ಹಾಕಿ, ನಂತರ ಅದನ್ನು ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿಕೊಳ್ಳಿ. ಮಿಕ್ಸ್ ಮಾಡಿದ ನಂತರ ಇದಕ್ಕೆ ಬೇಕಾಗಿರುವಷ್ಟು ಹಾಲನ್ನು ಹಾಕಿ, ಈ ಮಿಶ್ರಣವನ್ನು ಮಿಕ್ಸಿಗೆ ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಪೇಸ್ಟನ್ನು ಬಿಸಿ ಮಾಡಿ. ಬಿಸಿ ಮಾಡಿದ ನಂತರ ಈ ಪೇಸ್ಟನ್ನು ಹಣೆಗೆ ಲೇಪಿಸಿಕೊಳ್ಳಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ತಲೆನೋವು ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಪಾಹಿ ಮಾಂ ತಂದೆ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना। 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 चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता। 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 दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना। चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता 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 दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना। चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता। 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 दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना। चतुर्भुजा विशालाक्षी सर्वाभरणभूषिता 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 दुकूलवस्त्रसंवीता दिव्यमाल्यानुलेपना।